रूपान् हित्वा भूतपतीनतः नारायणकलासान्ता भजन्ति ह्यनसूयवः रजस्तमप्रकृतय समशीला भजन्ति वै पितृभूतप्रजेसाधीन् श्रीयैश्वर्यप्रजेत्सवः वासुदेव परादेवता पराभेता वासुदेव परामहा वासुदेव परायोगा वासुदेव परक्रियाः वासुदेव परज्ञानं वासुदेव परन्तपः वासुदेव परोधर्मो वासुदेव परागतिः वासुदेव परावेता वासुदेव परामहा वासुदेव परायोगा वासुदेव परक्रियाः वासुदेव परज्ञानं वासुदेव परन्तपः वासुदेव परोधर्मो वासुदेव परागतिः स एव तं ससर्जाग्रे भगवान् आत्ममायया सतत्सत्रूपाय सासौ गुणमव्या गुणो विभुः दया विलसिदेश वेषु गुणेषु गुणवानिवाहम् अन्तःप्रविष्ट आपादि विज्ञानेन विजृम्भिताः यथा ह्यवहितो वक्रे दारुष्वेकस्वयोनिषु नानेव पाति विस्वात्मा भूतेषु च तथा भवान् असौ गुणर्मयैर्भावे भूतसुष्मेन्द्रियात्मवे स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तत्गुणात् भावयात् येषु स्वत्वेन लोकान् वै लोकभावनः लीलावतारणो नुरतो देव दिव्यङ्नारतीषु इति श्रीमद्भागवते महापुराणे महारोहंस्यां संहितायां प्रथमस्कन्धद्वितीयोऽध्यायः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। सद्गुरुनाथ महाराज की जय। हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे। अथ प्रथमस्कन्धतृतीयोऽध्यायः। सूत उवाच जगृहे पौरुषं रूपं भगवान् महत्तातिभिः सम्भूतं षोडशकलम् आतो लोकसिंश्रियाः यस्यां वशेषयानस्य योगनिद्रां वितन्वतः नाभिहृताम्बुजादासीत् ब्रह्मा विश्वजाम्बतीः यस्याव्यवसं स्थाने कल्पितो लोकविस्तरः तस्मै भगवतो रूपं विसुप्तं सत्त्वमूर्जितम् बङ्क्यत्यतो रूपम् अथ प्रक्षुषा सहस्रभातोर्भुजाननाद्भुतं सहस्रमूर्तः सर्वनाक्षिनासिकं सहस्रमूल्यं परकुण्डलोल्लसाः एतत् नानावधारणां निधानं बीजमव्ययं यस्यां सामेन शुध्यन्ते देवदिर्यङ्नारदयः स एव प्रथमं देव गौमारं सर्गमास्थितः ससारदुस्सरं ब्रह्मसर्यम् अकण्ठितं तृतीयं तु भवायास्य रसादलगतां महीम् उद्धरिष्यम् उपादत्त यज्ञे सौकरं वपुः तृतीयं ऋषिसर्गं स देवर्षित्वम् उपेद्य सः दत्रं सास्पदमाचष्ट नैष्कर्म्यं कर्मणां यताः दुर्ये धर्मकलासर्गे नरनारायणा वृषेः भूद्भात्मो वसमो भेतम् अकरोद्दुस्सरं तपाः पञ्चमः कपिलो राम सिद्धेशकालविग्लुतम् प्रोवासासुरये सांख्यं तत्त्वग्रामविनिर्णयं षष्ठे अग्रेरवध्यध्वं वृतप्राप्तो नसूयया आन्विषीखीमलर्घाय प्रह्लादादिव्यवोचिवान् ततः सप्तमागुध्यां रुचेर्यज्ञो अभ्यजायतः सयामद्यै सुरगणै अपात् स्वयाम्भुवन्तरम् अष्टमे